कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं। सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। मन्दारमालं कुलितलिकाय कपालमालाक्षितशेखर्य दिव्यम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम्। इति कर्पूरनीराञ्जनदीपं समर्पयामि। इति कर्पूरनीराञ्जनदीपं समर्पयामि। इति कर्पूरनीराञ्जनदीपं समर्पयामि। इति कर्पूरनीराञ्जनदीपं समर्पयामि। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं। सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। इति कर्पूरनीराञ्जनदीपं समर्पयामि। इति कर्पूरनीराञ्जनदीपं समर्पयामि। इति कर्पूरनीराञ्जनदीपं समर्पयामि। इति कर्पूरनीराञ्जनदीपं समर्पयामि। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं। मन्दारमालं कुलितलिकाय कपालमालाक्षितशेखर्य दिव्यम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय। इति कर्पूरनीराञ्जनदीपं समर्पयामि। इति कर्पूरनीराञ्जनदीपं समर्पयामि। इति कर्पूरनीराञ्जनदीपं समर्पयामि। इति कर्पूरनीराञ्जनदीपं समर्पयामि। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं। सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। मन्दारमालं कुलितलिकाय कपाल
चन्द्रशेखरय दिव्यम्बराय च दिगम्बराय नमः शिवायै च नमः शिवाय इति कर्पूर निराञ्जनदीपं समर्पयामि। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम् इति कर्पूरनिराञ्जनदीपं समर्पयामि। इति कर्पूरनिराञ्जनदीपं समर्पयामि। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम् कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम् कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम् सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। मन्दारमालं कुलितलिकाय कपालमालाक्षितशेखर्य दिव्यम्बराय च दिगम्बराय नमः शिवायै च नमः शिवाय कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम् कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम् इति कर्पूरनिराञ्जनदीपं समर्पयामि। इति कर्पूरनिराञ्जनदीपं समर्पयामि। इति कर्पूरनिराञ्जनदीपं समर्पयामि। इति कर्पूरनिराञ्जनदीपं समर्पयामि। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम् कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम् सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। इति कर्पूरनिराञ्जनदीपं समर्पयामि। इति कर्पूरनिराञ्जनदीपं समर्पयामि। इति कर्पूरनिराञ्जनदीपं समर्पयामि। इति कर्पूरनिराञ्जनदीपं समर्पयामि। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम् कर्पूरगौरं
कपालमालार्चितशेखर्य दिव्यंबराय च दिगंबराय नमः शिवाय च नमः शिवाय। इति कर्पूरनीराञ्जनदीपं समर्पयामि। इति कर्पूरनीराञ्जनदीपं समर्पयामि। इति कर्पूरनीराञ्जनदीपं समर्पयामि। इति कर्पूरनीराञ्जनदीपं समर्पयामि। कर्पूरघोरं करुणावतारं संसारसारं भुजगेन्द्रहारं। कर्पूरघोरं करुणावतारं संसारसारं भुजगेन्द्रहारं। सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। मन्दारमालं कुलितालिकाय कपालमालार्चितशेखर्य दिव्यंबराय च दिगंबराय नमः शिवाय च नमः शिवाय। इति कर्पूरनीराञ्जनदीपं समर्पयामि। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम्। इति कर्पूरनीराञ्जनदीपं समर्पयामि। इति कर्पूरनीराञ्जनदीपं समर्पयामि। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम्। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम्। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम्। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम्। सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। मन्दारमालं कुलितालिकाय कपालमालार्चितशेखर्य दिव्यंबराय च दिगंबराय नमः शिवाय च नमः शिवाय। कर्पूरबारं करुणावतारं संसारसारं भुजगेन्द्रहारम्। कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारम्। इति कर्पूरनीराञ्जनदीपं समर्पयामि। इति कर्पूरनीराञ्जनदीपं समर्पयामि। इति कर्पूरनीराञ्जनदीपं समर्पयामि। इति कर्पूरनीराञ्जनदीपं
संसारसारं भुजगेन्द्रहारं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरघारं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरघारं करुणावतारं संसारसारं भुजगेन्द्रहारं मन्दारमालं कुलितलिकाय कपालमाला चितशेखर्य दिव्यंबराय च दिगंबराय नमः शिवाय च नमः शिवाय इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरघोरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरघोरं करुणावतारं संसारसारं भुजगेन्द्र कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि मन्दारमालं कुलितलिकाय कपालमाला चितशेखर्य दिव्यंबराय च दिगंबराय नमः शिवाय च नमः शिवाय कर्पूरबायं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारम् इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं
भवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि इति कर्पूर निराञ्जन दीपं समर्पयामि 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 कर्पूरघारं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरघारं करुणावतारं संसारसारं भुजगेन्द्रहारं मन्दारमालं कुलितलिकाय कपालमाला चितशेखर्य दिव्यंबराय च दिगंबराय नमः शिवाय च नमः शिवाय इति कर्पूर निराञ्जन दीपं समर्पयामि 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 कर्पूरघोरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरघोरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि मन्दारमालं कुलितालिकाय कपालमाला चितशेखर्य दिव्यंबराय च दिगंबराय नमः शिवाय च नमः शिवाय इति कर्पूर निराञ्जन दीपं कर्पूरघोरं करुणावतारं संसारसारं भुजगेन्द्रहारम् इति कर्पूर निराञ्जन दीपं समर्पयामि इति कर्पूर निराञ्जन दीपं समर्पयामि कर्पूरघोरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरघोरं करुणावतारं संसारसारं भुजगेन्द्रहारम् कर्पूरघोरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरघोरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी
सहितं नमामि मन्दारमालं कुलितलिकाय कपालमालाक्षितशेखर्य दिव्यम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय कर्पूरबायं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारम् इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारं मन्दारमालं कुलितलिकाय कपालमालाक्षितशेखर्य दिव्यम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरघोरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरघोरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि मन्दारमालं कुलितलिकाय कपालमालाक्षितशेखर्य दिव्यम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरगारं करुणावतारं
संसारसारं भुजगेन्द्रहारम् इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम् कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे अभवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि मन्दारमालं कुलितलिकाय कपालमालाक्षितशेखर्य दिव्यम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम् इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं मन्दारमालं कुलितलिकाय कपालमालाक्षितशेखर्य दिव्यम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं
भुजगेन्द्रहारम् कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्र कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि मन्दारमालं कुलितलिकाय कपालमालाक्षितशेखर्य दिव्यम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम् इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं मन्दारमालं कुलितलिकाय कपालमालाक्षितशेखर्य दिव्यम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं
भवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि मन्दारमालं कुलितलिकाय कपालमालाचितशेखरय दिव्यम्बरय च दिगगम्बराय नमः शिवाय च नमः शिवाय इति कर्पूर निराञ्जन दीपं समर्पया कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम् इति कर्पूर निराञ्जन दीपं समर्पया इति कर्पूरनिराञ्जनदीपं समर्पया कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम् कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम् कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि मन्दारमालं कुलितलिकाय कपालमालाचितशेखरय दिव्यम्बराय च दिगगम्बराय नमः शिवाय च नमः शिवाय कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम् इति कर्पूर निराञ्जन दीपं समर्पया इति कर्पूरनिराञ्जनदीपं समर्पया इति कर्पूर निराञ्जन दीपं समर्पया इति कर्पूरनिराञ्जनदीपं समर्पया कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम् सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि इति कर्पूर निराञ्जन दीपं समर्पया इति कर्पूरनिराञ्जनदीपं समर्पया इति कर्पूर निराञ्जन दीपं समर्पया इति कर्पूरनिराञ्जनदीपं
कपालमाला चितशेखर्य दिव्यंबराय च दिगंबराय नमः शिवाय च नमः शिवाय इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरघोरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरघोरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि मन्दारमालं कुलितालिकाय कपालमाला चितशेखर्य दिव्यंबराय च दिगंबराय नमः शिवाय च नमः शिवाय इति कर्पूर निराञ्जनदीपं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम् इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम् कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि मन्दारमालं कुलितालिकाय कपालमाला चितशेखर्य दिव्यंबराय च दिगंबराय नमः शिवाय च नमः शिवाय कर्पूरवारं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम् इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं
संसारसारं भुजगेन्द्रहारं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरघारं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं मन्दारमालं कुलितलिकाय कपालमाला चितशेखर्य दिव्यम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरघोरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्र कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि मन्दारमालं कुलितलिकाय कपालमाला चितशेखर्य दिव्यम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय कर्पूरबायं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारम् इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं
भवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरघारं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरकारं करुणरकारं संसारसारं भुजगेन्द्रहारं मन्दारमालं कुलितल्लिकाय कपालमालाचितशेखर्य दिव्यम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरघोरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरघोरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि मन्दारमालं कुलितालिकाय कपालमालाचितशेखर्य दिव्यम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारम् इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरघारं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारम् कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी
सहितं नमामि मन्दारमालं कुलितलिकाय कपालमालाक्षितशेखर्य दिव्यम्बराय च दिगम्बराय नमः शिवायै च नमः शिवाय कर्पूरबारं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारम् इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरघारं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारं मन्दारमालं कुलितलिकाय कपालमालाक्षितशेखर्य दिव्यम्बराय च दिगम्बराय नमः शिवायै च नमः शिवाय इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरघोरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरघोरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि मन्दारमालं कुलितलिकाय कपालमालाक्षितशेखर्य दिव्यम्बराय च दिगम्बराय नमः शिवायै च नमः शिवाय इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरगारं करुणावतारं
संसारसारं भुजगेन्द्रहारम् इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारम् कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारम् कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारम् सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि मन्दारमालं कुलितलिकाय कपालमालाक्षितशेखर्य दिव्यम्बराय च दिगम्बराय नमः शिवायै च नमः शिवाय कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारम् इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारम् कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारम् सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारं कर्पूरगारं करुणावतारं संसारसारं भुजगेन्द्रहारम् मन्दारमालं कुलितलिकाय कपालमालाक्षितशेखर्य दिव्यम्बराय च दिगम्बराय नमः शिवायै च नमः शिवाय इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि इति कर्पूरनिराञ्जनदीपं समर्पयामि